Chapter 9, sloka 6. यथाकाशस्थितो नित्यं, यथाकाशस्थितो नित्यं, यथाकाशस्थितो नित्यं, वायुः सर्वत्र गोमहान्, वायुः सर्वत्र गोमहान्, वायुः सर्वत्र गोमहान्, यथाकाशस्थितो नित्यं, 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 वायुः सर्वत्र गोमहान्, तथा सर्वाणि भूतानि, तथा सर्वाणि भूतानि, तथा सर्वाणि भूतानि, मत्स्थानीत्युपधारय, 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 तथा सर्वाणि भूतानि, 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 मत्स्थानीत्युपधारय, यथाकाशस्थितो नित्यं, वायुः सर्वत्र गोमहान्, तथा सर्वाणि भूतानि, मत्स्थानीत्युपधारय। Please like and share this video, because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.